ती गालिदानादिभिः तिरस्कृता वक्तमुक्त्वा विप्रलब्धा वंचिता सत्ता इदानीमेव क्षिप्ता अधिक्षिप्ता हता ताड़िता गुण क्रिया स्वरूपा अहंकार देहनाशे अपि न प्रतीकारं कुर्वन्ति इत्यर्थ। प्रतिकूलतया करणं तु दुरापास्तम् तत हेतु तद्भक्ता इति। अतः एव समर्थापि हि युक्तोऽयमर्थ सक्तो क्षमायाम् उचितत्वान्। एवं पितृअनुतापं निरूपणेन राज्ञा निर्दुष्टत्वं निरूप्य सदुष्टानुमोदनं युक्तमेवेत्य एव मम आशंक्यं परिहर्तुं ऋषिं स्तौति इति। अन्यकृतो अनेनपि पापेन सो अनुतप्तो जातः तत हेतु महामुनिरिति। भगवता अपि अनुचितं ज्ञातमिति भगवद्हृदये परिज्ञानात् महामुनित्वम्। किंच सर्पस्थापनेन स्वयं आज्ञा विप्रकृत तदपराधं मानसापि न स्मृतवान्। अतः परम्परायापि पाप भीरुत्वाच भगवद्हृदय ज्ञानात् दोषात् दर्शित्वाच महान् मुनिः उभयो तुल्यतोपसंहरति प्रायसीति। साधवो राजा मुनिश्च पक्रते सामान्यतस्तु सर्वे लोके सर्वत्रैव परिएर साधुभिः। इदानीं तेन राज्ञा ऋषि बालकेन च साधारणेन तु अन्ये द्वन्द्वेषु सुख दुःखादिषु योगं प्रापिता दुःखेषु योजिता न व्यथयन्ति सुखे च योजिता न दृश्यन्ति। तस्मात् एतयोः पश्चात् स्वभाव युक्तमेव तद उपपत्तिमः यत् आत्मगुणाश्रय इति। गुणाहर्षादय तेषाम् आश्रयो अंतःकरणमेव न तो आत्मा। अतः तेषाम् अंतःकरणाध्यासभावात् क्षोभाभाव उचित इति भावः। इति भागवत सेवेनां श्री लक्ष्मण भट्टात्मजं वल्लभ्य दीक्षित विरचितायां प्रथम स्कंदे 18 अध्याय विवरणं समाप्त। 19 अध्यायः सर्वदोष निवृत्तिस्तु पूर्व अध्याय निरूपिता प्रसादे अपि ईश्वर इच्छा तो व्यामोह भाव वर्णनात्। अधुना पूर्ण गुणता वैराग ज्ञान भक्तिषु यशः कर्म समाजासी भावेषु च निरूपते। एकोनविंश वैराग्यात् प्राये मुनि गणागमः तत पुष्टाते संदेहे सुखागमन इति यति। मुनयो भगवद्भक्त ज्ञानं द्रष्टुं हरे कथां श्रोतुश्च भावित ज्ञानात् विवादस्तु सुकुन्नलु। वैराग्यस्य प्रकर्षेण प्रकर्षो अत्र विवक्षित। ज्ञाने तुल्यापि देवर्षे त्याग भावान्न वर्तते। भार्गवस्यापि रामस्य व्यासस्यापि हरिस्तनो गुरुमेव स्वरूप आपि ज्ञानदानान्न वर्तते। जातिंस लक्षणोपेत सुख एव ततो गुरु एतद् अर्थमे भगवान् अवतीर्णो वसद्वय। ज्ञानोत्तरं रक्षा विष्णु अन्ते शिवात्मना। एवं पूर्व अध्याय राज्ञा शापो निरूपित। इदानीम् अद्भुत कर्मणो भगवत शाप फलम निरूप्यते। गंगा सत्संग ज्ञानानि तत प्रथमं वैराग्य परिणामः निरपेक्षम अनुताप लक्षणम तपसा स निरूप्यते चतुर्भिः। कृते पापे अनुतापो वै यस्य पुंसं प्रजायते प्रायश्चित्तं स्मृतं तस्य हरि संस्मरणं परमिति। हरि संस्मरणम् अंगभूतम् अनुतापं निरूपयन् भक्तस्य तद्भक्ति रूपमिति तदंगेन निरपेक्षेण सह निरूपयति। महीपतिरेति तथा समागत अस्य समपूर्णाद अंतरम यदा राजा विचारार्थं सिंहासन उपस्थितो महीपतिर्जात अतः तदेव पूर्वकृतं कर्म स्मृतवान्। ब्राह्मणस्य गले सर्पदान लक्षणं तु शब्देन पूर्वभावो निवारित। गह्यं निषिद्धत्वेन अपकीर्ति जनकत्वम् लोकद्वय नाशकमित्यर्थ। चिंतांतर परित्यागेन विशेषाकारेण तदेव चिंतयन् दुर्मना जातः। यद्यपि दंडादि प्रकारे चौरवधं करोति तदपि अनन्य द्वारा कारयति न तो साक्षात्। इदं तु स्वयमेव कृतमिति दुर्मना जातः। मनसा शोकजनकत्वात् दुष्टत्वम् शोके भगवत् स्मरणात् सुष्ठुत्वम् अनथा मूर्छेव स्यात्। तस्य अनुतापम् अभिलापम् अहो इति आश्चर्य। मया भगवद्भक्तेन धर्मपालकत्वेन अमेवं पाप अपराध रूपं
निशंकम अनार्यवत् स्वभाव दुष्टवत् कृतम् स्वभाव दुष्टो अपि न एतादृशे अपराधम करोति इति विषयं वर्णयति निरागसी ब्रह्मणि ग्रह तेजसी इति प्रमाण विचारेण लोक विचारेण वा निरपराधेन न दंड क्रियते किंच प्रमेय विचारेण अपि जीवेव दंडो न ब्रह्मणि नीति विचारेण अपि यत् सर्वनाशो न संभावित तत् दंड न तो गुप्त तेजसी सर्वनाशके मूढ़त्वाद गुणत्वाद न तैरेव दाह अन्यथा तावन्मात्र दाह स्यात् तर्हि किं कर्तव्यमिति आकांक्षायां विषय एव करिष्यति न मया किंचित् कर्तव्यमित्याह ध्रुवमिति ननु वैष्णवस्य तव न किंचित् भविष्यति इति आशंक्यमाह देवहेननादिति अंतःस्थितो भगवान एव तेन ध्यायमानः स तु देवालय रूपः अतो देवालयापकारे देव एव अपकृतो भवति इति भक्तो अपि भगवद्रोहम् आचरयन् नरकं भजेति न्याय अवध्रुवं व्यसनं भविष्यति व्यसनं नाम चिकित्सित सर्वपुरुषार्थ प्रतिबंध पूर्वक स्वस्य व्यापार सहित चित्त व्याकुलता तस्य द्विविधम् स्वाश्रय देहादि नाशक उपायं निवर्तं वा तत्र दुरत्ययं स्वाश्रय नाशकं व्यसनं दुःखेन अत्यन्तो आश्रयति दुःखरूपं फलं दत्त्वा साम्यति इति अर्थः अत्यं उत्कण्ठत्वात् शीघ्रमेव भविष्यति इत्यह नाति दीर्घादिति तदेव न ज्ञात इति अतिपदम् प्रतीकारम् अनन्तरमेव सर्वस्यापि अप्रतीकार्यतः परिज्ञानात् प्रतीकारक्रियतामिति आशंक्यमाह तद् अस्ति इति यस्य देहादि प्रीतो प्रियो भवति यस्य भगवद् अपराधे अपि देहादि रक्षणीयता भवति तस्य प्रतीकार प्रयत्न स्व अस्माभिः च यद् अनुष्ठेयमिति च न्यायेन अस्माकं तदभीष्टमेव अतः पार्थते तदस्तु काममिति व्यसनस्य संकोचो मास्तु देहादि नाशस्य अस्माभिरेव चिकित्सितत्वान् यथा प्रार्थना हेतु अगनिष्कृता इति पापोनोदनाय मे इति साक्षात् ममैव अस्तु न अन्यापराधो धर्मः तदर्थं धर्मनाशो अनुचितः असमानत्वाच्च तत्र यथा न कुर्यादिति शरीरे विद्यमाने साक्षात् कारणं संभवति शरीराभावे तु राज्यपुत्रादि द्वारा अतः अद्वा साक्षात् देव अस्ति इति अर्थः ननु अतिरागिनो अपि एवं मुक्तिः संभवति इति तद्व्यावृत्त्यर्थं प्रासिक दोष परिहारार्थं च आह अद्यवेति शेष रक्षार्थं न अस्माभिः प्रार्थना किंतु साक्षात् संबंधात् भावार्थम अतो ब्राह्मणम अपराध निमित्तिक देहनाशः साक्षात् प्रकोपितो ब्रह्मकुला अनलो राज्यम सेना धनम च नाशयितु सात्विक राजस तामस कृता तावदेव तयं भवति ततः तत्कारणात् दष्टस्य च समाप्तत्वात् निष्पत्तिहं दहतु ततः साधकत्वमः अभद्रस्य न विद्यते भद्रमस्ति न हि कल्याण दृष्टे प्रबुद्धे विद्यमाने पापी असि धर्मी भवति अतः अपौषधम तेव विगुणस्य गुण इति न्यायेन पुण्यभावे राज्यादिनं दोषजनकत्वात् अभाव प्रार्थना युक्तेत्यः पुनः न मे अभूदिति सकृज्ञातं तन्निमित्तदहार्थम् उपयुज्यते अतः समीचीनं जातमिति विचारेण नैश्चित्यं श्लोकतयार्थ महतामपि फलप्राप्तो सह सुहाभाव एव विलम्ब हेतुः अतः स्पृहया जातत्वात् कदा भविष्यति इति चिन्तयन् अथ तदन्तरमेव शापं शृणोत् इत्यह स चिन्तयति इत्थमिति पूर्वोक्त प्रकारेण समीक अपेक्षित ब्राह्मण अमुखात् तक्षकाख्यो निरुति वीर शृणोत यद्यपि इति च पदं नास्ति न वा तथा पदं तथापि यथा पदस्य सम्बन्धिनो विद्यमान अयथा निरुति तथा अशृणोदित्यर्थ सर्वतः फला पदार्थस्य जातत्वात् प्रकारस्यैव अज्ञानात् अनधिकृतार्थ गन्तुत्वेन प्रकारस्यैव श्रोतव्यत्वम् सर्व अस्य मृत्युवेष्टा इति श्रुते मृत्यु अंतराभावात् न तक्षकस्य मृत्यु हेतुत्वमपि तु मृत्युत्वमेवेत्या तक्ष आख्या इति
एवं श्रुत्वा यत् कृतवान् तदहा स साधु मेनेति स इति पूर्वोक्त राजा अन्यथा इदानीं विचारस्य कर्तव्यत्वे शीघ्रं साधु मननं न संभवेत् ततश्च कर्तव्य निर्धारात् भावात् परिमित काले विलम्बो भवेत् तदा न चीरेति स न चीरेण साधु मेने किंतु शीघ्रमेव इत्यार्थः तक्षकः नलस्य साधुत्वे हेतु प्रसक्तस्य विरक्तस्य कारणमिति विषयेषु प्रसक्तस्य विषयभोगस्य हेतुत्वं ज्ञापयन् समाश्रमः नित्यसापेक्षत्वात् समर्थ समासः एवं निरपेक्षतां निरूप्य कर्तव्यत्वेन संन्यास लक्षणं वैराग्यमः अथो इति यहाँ अमुक्तार्थ फल भोग विरागो न ज्ञानार्थम किंतु भगवत सेवार्थमिति ज्ञापयितुमः कृष्णांग्री सेवाम् अधिमन्यमानेति अतएव लोकपद प्रयोगः न तो लोके भोग परित्याग भक्ति मार्गेण भगवत सेवया शरीर मात्र साध्यत्वात् ननु सापेन अयम् एव करोति परित्यागात् अतः कथमस्य भक्तत्वम् इति आशंक्यमाः विमर्शितो हेयतया पुरस्त्वादिति पूर्वमेव त्यक्तव्याम् इति भगवत सेवार्थं विचारितो केवल शरीरेण भगवत सेवां करिष्यति तथा शरीरस्य क्रियान्तरे विनियोगाभावार्थम् अनशनं कृत्वानित्या उपाविशत प्रायमिति च अनशनम् प्रायस्य सर्वत्र अन्न परित्याग रूपस्य भगवद्गतेन अभीष्टत्वात् प्रायस्य कर्मत्वम् अन्यथा तादत् अर्थे चतुर्थी स्यात् अन्नमयत्वात् शरीरस्य तद्भावे कैवल्यं वैकल्येन च सेवाम् अभावात् आशंक्य अमर्तानां नदीत्वात् गंगा समीप उपविष्ट न विद्यते मर्त येषां देवानां तेषां नदी प्रत्यहम् अन्न भक्षणेन देहे वृद्धिक्षयो जायमानत्वाच्च पूर्वं साधनत्वेन गृहीतस्य देहस्य नाशदेहान्तरस्य च साधकत्वं संदेहात् गंगायाच तथा कथंचित् वस्तु स्थापकत्वात् गंगातीरे प्रायः अमर्तत्वं नदीकृतमेव तत्तीरे जाता अमर्त्या भवन्ति अतः इदमपि शरीरम् उत्तरोत्तरं केवल तेजसा निष्पाद्यमानं गंगा संबंधात् अमर्तत्वमापन्नं ततः भगवत सेवायां फलमुख्याधिकारी भविष्यति तथा यत्न इदानीन्तनानाम् आदिभौतिकत्वादि आदिभौतिकरूपेण स अभिव्यक्ता न तत्फलं साधयति। श्लोक 5 एवं योग देह फल रूपम उपयोगमाह ये वै लसदिति अधिकारी शरीरं प्राप्य भगवत सेवायां प्रथमतः चरण प्रक्षालनम भावनायां सतां क्रियमाणायां प्रक्षालनम जातमिति अभिज्ञापिका गंगा तस्य अभिज्ञापकं रूपमाह आ ब्रह्मसदनेन ब्रह्मकर्तुक चरण प्रक्षालनात् पूर्वं नित्य पूजायां लक्ष्मी समर्पित तुलसी चरणारविन्दे स्थिता भक्त कार्यार्थं व्यापृतस्य भगवत चरणस्य स्थित्य तदनन्तरं प्रतिपत्तो रहन्ति संपरिस्वक्त इति न्यायेन कुत प्राणी पुण्यपुञ्जस्य सम्बन्धिनां भक्तत्वे सति भगवदीय शरीर निष्पादनार्थं भगवत चरणेन सम्बन्धं प्राप्य भक्तानां तत्सम्बन्धे तादृश शरीरं निष्पादयितुं शीतस्य चरण प्राप्ति पूर्वमेव तत्प्राप्ति साधकत्वं गंगायां वदति कृष्णांग्रेति शीतुलस्या विनिश्चितो यो अंघ्रिरेणुः अनेन तस्मिन् शरीरे भक्तत्व भक्तयो सहज संबंधे हेतुरुक्त बहुनां भूमौ स्थितानां भक्तानां तादृश शरीर निष्पादनार्थं कृष्ण अंघ्रिरेणवयो अभीत अधिका यस्य तादृशम् अम्बो नयतीति अम्बुनेत्री परिमितं च गंगाजलम् परिमितं च कमलम्